उत्तिष्ठ लोककल्याण सूर्यनारायण प्रभो। सप्ताश्वरश्मिरथसन्ततलोकचार श्रीद्वादशात्मकमनीय त्रिमूर्तिरूपा सन्ध्यात्रयार्चितवरेण्य दिवाकरेश श्रीसूर्यदेव भगवन् कुरु सुप्रभातम्। अज्ञानगाढतमसः पटलं विदार्य ज्ञानातपेन परिपोषयसीह लोकम्। आरोग्यभाग्यमपि सम्प्रददासि भानो श्रीसूर्यदेव भगवन् कुरु सुप्रभातम्। छायापते सकलमानवकर्मसाक्षिन् सिंहाक्षरास्यधिपपापविनाशकारिन् पीडोपशान्तिकरपावनका।